एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे हि आदिमे लब्धजन्मा ब्रह्मा भूयः त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितानि अहानि तावन्मिताश्च रजनीः बहुशो निनाया निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयम् आहुरतोऽस्य रात्रिम् अस्मादृशां पुनः अहर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं सः भवत्प्रसादात् प्राग्ब्रह्मकल्पजनुषाञ्च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धम् अतिवृत्य हि वर्ततेऽसौ तत्र अन्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामः त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुः तदेदमे कार्णवमास विश्वम् तवैव वेशे फणिराज्यशेषे जलैकशेषे भुवने स्मशेषे आनन्द सान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेति आदिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्र अखिलजीवधाम्ना चतुर्युगाणाञ्च सहस्रमेवं त्वयि प्रसुप्ते पुनः अद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्रबोधयत् त्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिं ततः त्वदीयात् अयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानं तदेतत् अम्भोरुहकुड्मलं ते कळेबरात् तोयपथे प्ररूढं बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिः ध्वान्तम् अलं न्यकृन्तत् सम्फुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिः आविरासीत् स्वयं प्रबुद्धाखिल वेदराशिः अस्मिन् परात्मन् ननु पाद्मकल्पे त्वमित्थम् उत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालयवास विष्णो। ओं तत्सदिति श्रीमन्नारायणीये अष्टमं दशकं समाप्तं। श्रीहरये नमः। रमारमण गोविन्द गोविन्द। श्रीकृष्णार्पणमस्तु।